Pushpam Veda, so many of you are familiar with that. But this particular mantras are specifically dedicated for this prayer. So I'm going to be reciting that part of the mantra, and then at the end, you will come and offer the flowers here, and also, of course, a part of the flowers you can offer to the ancestors as well. Om Sahasrasirisham Devam Visvaksham Visvasambhavam Visvanhagayanam Devam अक्षरं परमं पदं विश्वतत्परमान् नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तत्विश्वमपजीवते पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योति आत्मनारायणपरः नारायणपरं ब्रह्म तत्त्वनारायणपरः नारायणपरोऽध्याता ज्ञानं नारायणपरः हेच्छगं जिच्छगत् सर्वं दृश्यते श्रोयते विभां अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमप्यजं कविगं समुद्रेऽन्तं विश्वसम्भवम् पद्मघोषप्रतीकाशकं हृदयं चाप्यतोमुखम् अतो निष्ठ्यापितस्यान्ते नाप्याम् उपरितिष्ठति ज्वालभालाकुलं पाति विश्वस्याय धनं वहत् सन्ततगं शिलापि स्थूलं पत्यां कोशसन्निभम् तस्यां शुशिरकं सूक्ष्मं तस्मिन् सत्त्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्युर्विस्तुतो मुखः शोग्रभक्विभजन् तिष्ठन्नाहारमजरकविः तीर्थगोत्रमदः साये रश्मजस्तस्य सन्तता सन्तापयति स्वं देहमापाततलमस्तकः तस्य मध्ये वन्यसिकामीयो त्वा व्यवस्थितः नीलथो जलमध्यस्था विद्युल्लेके वपास्वरान् नीवारशोकवद्धन्वीन् पीथापाः स्वत्यनोपमान् तस्याः शिखाया मध्ये परमा आत्मा व्यवस्थितः सब्रह्मश्च शिवः स हरिश्चेन्द्र सोऽक्षरपरमस्वराट् ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् विष्णोत्मकं वेत्यानि प्रवोचं यत्पात्तिभानि विभवे रजाकंसियो अस्खभाजदुत्तरकं सतश्चन्द्रचक्रमाणः त्रेधोर्गाजो विष्णो ददाटमसि विष्णोः पृष्ठमसि विष्णोस्तत्रे एस्थ विष्णोस्सूरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा पृथक् विष्णुस्वपदे भीत्याज मृगो न भीमत्कुचरो गिरिष्ठाः दश्रोण इति श्रव इच्छमानाः यो वेदादोस्वरभ्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतिरेन स जपरस्वमहेश्वरः यज्ञो वै विष्णुः यज्ञदेवान् तथ प्रतिष्ठते श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाजी स्वाहेति ॐ अवायिताभ्यो शुभ्राभ्यो देवताभ्यो नमो नमः अग्ने नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि नमस्ते नमस्ते गार्हपत्याय नमस्ते दक्षिण आग्नये नमः आहवनीयाय महावेद्ये नमो नमः काण्डद्वयोक उपपाध्याय
karma brahma swarupine swargha apavargha rupaya yagneshaya namo namaha yagneshachyuta govinda madhava ananta keshavaha Krishna Vishnu, Rishikesha, Vasudeva, Namostute, Namo Brahmanya, Devaya, Go Brahmana, Hitaya cha, Jahat Hitaya, Krishnaya, Govindaya, Namo Namaha, Namo. नमस्वधाये स्वाहाये नित्यं एव नमो नमः।